श्रीमद् वाल्मीकिरामायणं बालकाण्डं षट्त्रिंशः सर्गः। विश्वामित्रकृतं शिवपार्वतीसुरतवर्णनं तत्सुरतस्य कालातीतत्वे देवानां याचनं तेन संक्रुद्धो माया देवानां धरण्याश्च शापः सेनापतिम् अभीप्सतां देवानां पितामह समीपे याचनं च। उक्तवाक्ये मुनौ तस्मिन्नुभौ राघवलक्ष्मणौ प्रतिनन्द्य कथां वीरावू चतुर्मुनिपुङ्गवं धर्मयुक्तमिदं ब्रह्मन् कथितं परमं त्वया दुहितु शैलराजस्य ज्येष्ठाय वक्तुमर्हसि। विस्तरं विस्तरज्ञोऽसि दिव्यमानुषसम्भवं त्रीन् पथो हेतुना केन प्लावये लोकपावनी कथं गङ्गा त्रिपदगा विश्रुता सरिदुत्तमा त्रिषु लोकेषु धर्मज्ञ कर्मभिः कैः समन्विता तथा ब्रुवति काकुत्स्थे विश्वामित्रस्तपोधनः निखिलेन कथां सर्वामभि ऋषिमध्ये न्यवेदयत् पुरा राम कृतोद्वाहः शितिकण्ठो महातपाः। दृष्ट्वा च भगवान् देवीं मैथुनायोपचक्रमे तस्य चङ्क्रीडमानस्य महादेवस्य धीमतः शितिकण्ठस्य देवस्य दिव्यं वर्षशतं गतं न चापि तनयो राम तस्यामासीत् परन्तप सर्वे देवा समुद्युक्ताः पितामहपुरोगमाः। यदि होत्पद्यते भूतं कस्तप्रतिसहिष्यति अभिगम्यसुरा सर्वे प्रणिपत्येदमब्रुवन् देवदेव महादेव लोकस्यास्य हिते रत सुराणां प्रणिपातेन प्रसादं कर्तुमर्हसि न लोका धारयिष्यन्ति तव तेजः सुरोत्तम ब्राह्मेण तपसा युक्तो देव्या सह तपश्चर त्रैलोक्यहितकामार्थं तेजस्तेजसि धारय रक्ष सर्वान्निमाल्लोकान्नालोकं कर्तुमर्हसि। देवतानां वच श्रुत्वा सर्वलोकमहेश्वरः भाडमेत्य ब्रवीत् सर्वान् पुनश्चेदमुवाचः धारयिष्याम्यहं तेजस्तेजसैव सहोमया त्रिदशा पृथिवी चैव निर्वाणमधि गच्छतु यदिदं क्षुभितं स्थानान् मम तेजो ह्यनुत्तमं धारयिष्यति कस्तन्मे ब्रुवन्तु सुरसत्तमाः। एवमुक्तास्ततो देवा प्रत्युचुर्वृषभध्वजं यत्तेज क्षुभितं ह्यद्य तद्धरा धारयिष्यति। एवमुक्तः सुरपति प्रमुमोच महाबलः तेजसा पृथिवीयेन व्याप्ता सगिरिकानना ततो देवा पुनरिदम् ऊचुश्चापि हुताशनम् आविशत्वं महातेजो रौद्रं वायुसमन्वितः तदग्निना पुनर्व्याप्तं सञ्जातं श्वेतपर्वतं दिव्यं शरवणं चैव पावकादित्यसन्निभम्। यत्र जातो महातेजः कार्तिकेयोऽग्निसम्भवः अतो मां च शिवं चैव देवासर्षिगणांस्तदा तथा पूजयामासुरस्यर्थं सुप्रीतमनसस्तदा। अथ शैलसुता राम त्रिदशानिदमब्रवीत्
समन्युरशपः सर्वान् क्रोधसंरक्तलोचन यस्मान्निवारिता चाहं संगता पुत्रकाम्यया अपत्यं स्वेषु दारेषु नोत्पादयितुमर्हत अद्य प्रभृति युष्माकम् अप्रजा सन्तु पत्न्यः पत्न्यो न जनयिष्यन्ति अद्य प्रभृति चात्मजान् एवमुक्त्वा सुरान् सर्वान् शशाप पृथिवीमपि अवनेनैकरूपा त्वं बहुभार्या भविष्यसि न च पुत्रकृतां प्रीतिं तत्क्रोधकलुषीकृता प्राप्स्यसे त्वं सुधुर्मेघो मम पुत्रमनि मनिच्छति तान् सर्वान् पीडितान् दृष्ट्वा सुरान् सुरपतिस्तदा गमनायोपचक्राम दिशं वरुण वरुणपालितां स गत्वा तप आतिष्ट्वाष् पार्श्वे तस्योत्तरे गिरेः हिमवत्प्रभवे शृङ्गे सह देव्या महेश्वरः येष ते विस्तरो राम शैलपुत्र्या निवेदितः गङ्गायाः प्रभवं चैव शृणु मे सह लक्ष्मण इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे षट्त्रिंशः सर्गः।